जय श्रीमन्नारायण। उत्तर अमेरिकायाम् अर्कन्सा नगरे बेण्टन्विल् क्षेत्रे स्थित श्रीरामानुजदास श्रीमन् वेणुगोपालमहोदयः भगवद्गीतायाः भाष्यं दत्तवान्। इदानीं तस्य भाष्यं संस्कृतभाषायां शृण्वन्तु। पञ्चदशोऽध्यायः पुरुषोत्तमप्राप्तियोगः। अष्टमः श्लोकः। शरीरं यदवाप्नोति यच्चापि उत्क्रामति ईश्वरः गृहीत्वा एतानि संयाति वायुर्गन्धा निवासयात्। ओम। गीताचार्यः श्रीकृष्णपरमात्मा सार्जुनम् अस्मान् सर्वान् पुरुषोत्तमप्राप्तियोगं शिक्षयति। परमात्मा वदति, अर्जुन, शरीरस्य इन्द्रियाणां च आत्मा एव ईश्वरः भवति। यदा आत्मा एकं शरीरं त्यक्त्वा अन्यं प्रविशति, तेन सह मनः, इन्द्रियाणि तथा पञ्चभूतानां सूक्ष्म अंशान् च गृहीत्वा संयाति। यथा वायुः पुष्पाणां गन्धम् एकस्मात् स्थानात् वहति, तथैव आत्मा एकस्मात् शरीरात् अन्यशरीरं, मनः, इन्द्रियाणि तथा पञ्चभूतानां सूक्ष्म अंशान् च वहति। अर्जुन, एकस्मात् शरीरात् अन्यं शरीरं यदा प्रविशामः, तदा कान् स्वीकृत्य गच्छामः इति श्रीकृष्णपरमात्मा अत्र वर्णयति। अतः यदा शरीरं त्यक्त्वा अन्यं शरीरं प्रविशामः, तदा अस्माभिः सह मनः, इन्द्रियाणि, पञ्चभूतसूक्ष्मांशाः तथा तेषां सञ्चितकर्मफलानि अपि स्वीकृत्य गच्छामः इति अवगच्छामः। अतः यदा अस्मिन् शरीरे स्मः, सर्वाणि सत्कर्माणि श्रीमन्नारायणे कृतपूजा इति मत्वा कुर्मः। श्रीमन्नारायणप्राप्तिः एव अस्माकं जीवलक्ष्यं। पुनः शरीराणि न स्वीकर्तव्यम् इति निश्चयं कुर्मः। श्रीमन्नारायणस्य दिव्यपदं प्राप्तुं श्रीमन्नारायणे एव शरणागतिं कुर्वन्तः श्रीकृष्णपरमात्मनः वचनानि अनुसरामः। शरीरं यदवाप्नोति यच्चापि उत्क्रामतीश्वरः गृहीत्वा एतानि संयाति वायुर्गन्धा निवासयात्। श्रीमद्भगवद्गीतायाः सारांशः, अष्टप्रतिज्ञाः च। श्रीकृष्णपरमात्मना भगवद्गीतायाः 18 अध्याये 65 श्लोकात् 70 श्लोकेषु 8 विषयाः गीतायाः सारांशरूपेण उक्ताः सन्ति। श्रीकृष्णः वदति, एतेषाम् 8 विषयाणाम् अनुसारिणः एव मम प्रियाः, अहं तान् सर्वथा रक्षिष्यामि इति। श्रीकृष्णपरमात्मनः सम्पूर्णां भगवद्गीतां श्रुत्वा अर्जुनः वदति यत् करिष्ये वचनं तव इत्युक्ते, हे कृष्ण, भवान् यथा वदति तथैव करिष्यामि। अत एव श्रीकृष्णः सर्वविधसाफल्येन जयेन च अर्जुनम् अनुगृहीतवान् अस्ति। वयमपि एतान् 8 विषयान् अनुसरेम इति प्रतिज्ञां कुर्मः। अस्य वचनस्य अपेक्षया अन्यपूजा, तपः, यज्ञः किमपि नास्ति एव। एताः 8 प्रतिज्ञाः स्वमनसि, हृदये च धारयन्तु। एतया प्रतिज्ञया श्रीकृष्णस्य प्रीतं मुखं वयं पश्येम। इदानीम्
अस्माकम् अष्टप्रतिज्ञाः। भो श्रीमन्नारायण, यथा सूचितं भवता अहं सदा भवन्तं ध्यायामि। भो श्रीमन्नारायण, यथा उपदिष्टं भवता अहं सदा भक्तो भवामि। भो श्रीमन्नारायण, भवान् यावत् तृप्तिः भवेत् तावत् भवन्तं सेविष्ये। भो श्रीमन्नारायण, मम महती विश्वासः यत् अहं भवतः भक्तोऽस्मि। बद्धाञ्जलि भूत्वा भवन्तं सदा वन्दे। भो श्रीमन्नारायण, अहं भवतः वचनानि स्मरामि। मामेकं शरणं व्रज। भो श्रीमन्नारायण, भवतः चरणे एव आगतोऽस्मि। भो श्रीमन्नारायण, पुनः स्मरामि भवतः वचनं, मा शुच। अहं कदापि न दुःखो भवामि। भो श्रीमन्नारायण, श्रीमद्भगवद्गीताम् अस्मभ्यं दत्त्वा अस्मान् सर्वान् अनुगृहीतवान् अस्ति। प्रतिदिनं भगवद्गीतायाः एकं श्लोकं वा शृणोमि उत वदामि इति प्रतिज्ञां करिष्ये। भो श्रीमन्नारायण, सर्वेभ्यः मानवेभ्यः भगवद्गीता भवता अनुगृहीता अस्ति। अज्ञातेभ्यः जनेभ्यः अपि एतां भगवद्गीतां नेतुं यतिष्ये। भो श्रीमन्नारायण, यथा भवता उक्तं तथा करिष्ये। यथा भवतः इच्छा तथैव आचरणं करिष्ये। भवतः एव सेवां करिष्ये। यदि एवं श्रीमन्नारायणस्य वचनं पालयेम तर्हि तदेव प्रत्येकस्य पूजा भविष्यति। पूर्णविश्वासेन पुनः प्रतिज्ञां कुर्मः। भो श्रीमन्नारायण, करिष्ये वचनं तव। शरीरं यदवाप्नोति यच्चापि उत्क्रामति ईश्वरः गृहीत्वा एतानि संयाति वायुर्गन्धा निवासयात्। ओम शरीरं यदवाप्नोति यच्चापि उत्क्रामतीश्वरः गृहीत्वा एतानि संयाति वायुर्गन्धा निवासयात्।